ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। ॐ अथ पुरुषो ह वै नारायणो कामयत प्रजाः सृजयेति नारायणात् प्राणो जायते मनः षड्वेन्द्रियाणि च वायुर्ज्योतिरापः पृथिवी विश्वस्य धारिणी नारायणाद् ब्रह्मा जायते नारायणाद् रुद्रो जायते नारायणादिन्द्रो जायते नारायणात् प्रजापतयः प्रजायन्ते नारायणाद्वादशादित्या रुद्रा वसवः सर्वाणि च छन्दागुंसि नारायणदेव समुत्पद्यन्ते नारायण प्रवर्तन्ते नारायणे प्रलीयन्ते। ॐ अथ नित्यो नारायणः ब्रह्मा नारायणः शिवश्च नारायणः शक्रश्च नारायणः द्यावा पृथिवी च नारायणः कालश्च नारायणः दिशश्च नारायणः ऊर्ध्वश्च नारायणः अधश्च नारायणः अन्तर्बहिश्च नारायणः नारायण एवेदग्गुं सर्वं जदभूतं जच्च भाव्यं निष्कलो निरञ्जनो निर्विकल्पो निराख्यातः शुद्धो एवै देवो एको नारायणः न द्वितीयोऽस्ति कञ्चित् य एवं वेद स विष्णुरेव भवति स विष्णुरेव भवति। ओमित्यग्रे व्याहारेत नम इति पश्चात् नारायणे परिसरणात् आमेत्यक्षरे व्याहरी नम इति द्वे अक्षरे नारायणेति पञ्चाक्षराणि एतद्वै नारायणाष्टाक्षरं पदम् यो ह वै नारायणाष्टाक्षरपदमध्येति अनुपसर्येति विन्दे प्रजापत्यगुंरायस्पोषम् एतद्वै नारायणाष्टाक्षरं पदम् यो ह वै नारायणाष्टाक्षरं पदमध्येति अनुपरबुब्रवस्मायुरेति विन्दते प्रजापत्यगुंरायस्पोषं गौपत्यम् ततो मृतत्वमश्नुते ततो मृतत्वमस्वनित इति ज एवं वेद प्रत्यागनन्दं ब्रह्मपुरुषं प्रणवस्वरूपम् अकार उकार मकार इति तानकेधा साभरतद्येति दामेति यमुक्त्वा मुच्येति योगी जन्म संसार बन्धनात्। ॐ नमो नारायणायेति मन्त्रोपासकः वैकुण्ठभुवनलोकं गमिष्यति तदिदं परं पुण्डरीकं विज्ञानधनं तस्माद्दिदावनमात्रम् ब्रह्मण्यो देवकी पुत्रो
ब्रह्मण्यो मधुसूदनो सर्वभूतस्थमेकं नारायणं कारुणरूपमकारप्रब्रह्मो एतदर्थवः शिरोधीयते प्रातरधियानो रात्रिकृतं पापं नाशयति सायमधियानो दिवसकृतं पापं नाशयति मध्याह्निमादित्याभिमुखाधियानः पञ्चपातकोपातप्रकातप्रमुच्यते सर्ववेदपारायण पुण्यं लभते नारायण सायुज्यमावनोति नारायण सायुज्यमावपापनोति ज एवं वेद इत्युपनिषत्। ॐ शान्तिः शान्तिः शान्तिः। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्।